श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। दशकं 73 भगवतः मथुरापुरयात्रा। निशमय्यतवाथयानवार्तां भृशमार्ताः पशुपालबालिकास्ताः। किमिदं कथन्वितीमाः समवेताः परिदेवितान्यकुर्वन्। करुणानिधिरेष नन्दसूनुः कथमस्मान् विसृजेत् अनन्यनाथाः। बत नः किमु दैवमेवमासीत् इति तास्त्वद्गतमानसा विलेपुः। चरमप्रहरे प्रतिष्ठमानः सह पित्रा निजमित्रमण्डलैश्च। परितापभरं नितम्बिनीनां शमयिष्यन् व्यमुचः सखायमेकम्। अचिरादुपयामि सन्निधिं वो भविता साधुमयैव सङ्गमश्रीः। अमृताम्बुनिधौ निमज्जयिष्ये द्रुतमित्याश्वसितावधूर्अकार्षीः। सविषादभरं सयाञ्चमुच्चैः अतिदूरं वनिताभिरीक्ष्यमाणः। मृदु तद्दिशि पातयन् अपाङ्गान् सबलो क्रूररथेन निर्गतो भूः। अनसा बहुलेन वल्लभानां मनसा चानुगतोऽथ वल्लभानां। वनमार्तमृगं विषण्णवृक्षं समतीतो यमुना तटीम् अयासीः। नियमाय निमज्य वारिणि त्वाम् अभिवीक्ष्याथ रथेऽपि गान्धिनेयः। विवशो जनि किन्विदं विभोस्ते ननु चित्रं त्ववलोकनं समन्दात्। पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे। अरिकम्बुगदाम्बुजैः स्फुरन्तं सुरसिद्धौघपरीतमालुलोके। सतदा परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः। अविलोक्य पुनश्च हर्षसिन्धोः अनुवृत्त्या पुलकावृतो ययौ त्वां। किमु शीतलिमा महाञ्जले यत् पुलकोऽसाविधिचोदितेन तेन। अतिहर्षनिरुत्तरेण सार्धं रथवासी पवनेश पाहि मां त्वं। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।